अथ श्री महामृत्युंजय कवचम् श्रीभैरव उवाच शृणुष्व परमेशानि कवचम् अनुमोदितम् महामृत्युंजयाख्यस्य न देयं परमाद्भुतम् यं धृत्वा च पठित्वा च यं श्रुत्वा कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। ॐ अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री मृत्युंजय रुद्रो देवता। ॐ बीजं जूं शक्तिः शः कीलकम् औमिदितत्वं चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाला विचित्रिते तत्र संचिन्तये साध्यं मृत्युं प्राप्तो विजीवति। ॐ जूं सः ॐ शिरा पातु देवो मृत्युंजयो मम श्रीशिवो वैललाटं च ॐ हौं भृगो सदाशिवः नीलकण्ठो वदान्नेत्रे कपर्दी मे वदाच्छ्रुति त्रिलोचनो वदान्मण्डौ नाशां मे त्रिपुरान्तकः मुखं पीयूषगर्भृत् ओष्ठौ मे कृत्तिकाम्बरः अनुं मे हाटकेशानो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्दौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिदानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षा पशुपतिर्मम कुक्षिं कुबेरवदनः पार्श्वौ मे बालशासनः सर्वः पातु तथा नाभिं सूर्ये पृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरु मे भगघातकः जागरूको वदाज्ञानु जङ्घे मे कालभैरवः गुल्फोपायात् जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धापर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातुर्देश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः ऐशान्यामीश्वरापायात् आग्नेयामग्निलोचनः नैऋत्यां सम्पुरम्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादोऽन्यो महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो विशान्ते मां महोदयः सर्वदा सर्वदा पातु ॐ जूं सः ॐ मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं
पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं यदिदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चलेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिभात् गोपनीयं स्वयोनिभात्